सावन के पवित्र महीने में जो भी व्यक्ति भगवान शंकर के 21 नामों का जाप अथवा श्रवण करता है, उसके सारे पाप धुल जाते हैं, उसकी सारी गरीबी दूर हो जाती है। और इस सावन माह में चूंकि भगवान शंकर स्वयं धरती पर होते हैं, तो वह प्रत्येक व्यक्ति की इच्छाओं का सम्मान करते हैं और उनकी इच्छा को अवश्य ही प्रदान करते हैं। तो आप भी देर न करें और भगवान शिव का ध्यान रखते हुए भगवान शिव के इस 21 नामों का श्रवण अवश्य करें। यदि आप अपने जीवन में सब कुछ प्राप्त करना चाहते हैं तो आपको सर्वप्रथम ईश्वर की कृपा प्राप्त करनी होगी। तो चलिए प्यारे शिव भक्त, भगवान शंकर के इस 21 नामों का जाप श्रवण शुरू करते हैं। ओम श्री कंठाय नमः, ओम शूलपाणये नमः, ओम सिपिविष्टाय नमः, ओम वृषभारूढ़ाय नमः, ओम वृषांकाय नमः, ओम तिरुपांतकाय नमः, ओम कैलाशवासिने नमः, ओम जटाधराय नमः, ओम मृगपाणये नमः, ओम परशुहस्ताय नमः, ओम भीमाय नमः, ओम कृपानिधये नमः, ओम कालकाय नमः, ओम ललाटक्षाय नमः, ओम गंगाधराय नमः, ओम अंधकारशूरसूदन नमः, ओम कामरये नमः, ओम कपालिने नमः, ओम श्रीकंठाय नमः, ओम शूलपाणये नमः, ओम सिपिविष्टाय नमः, ओम वृषभारूढ़ाय नमः, ओम वृषांकाय नमः, ओम तिरुपांतकाय नमः, ओम कैलाशवासिने नमः, ओम जटाधराय नमः, ओम मृगपाणये नमः, ओम परशुहस्ताय नमः, ओम भीमाय नमः, ओम कृपानिधये नमः, ओम कालकाय नमः, ओम ललाटक्षाय नमः, ओम गंगाधराय नमः, ओम अंधकारशूरसूदन नमः, ओम कामरये नमः, ओम कपालिने नमः, ओम श्रीकंठाय नमः, ओम शूलपाणये नमः, ओम सिपिविष्टाय नमः, ओम वृषभारूढ़ाय नमः, ओम वृषांकाय नमः, ओम तिरुपांतकाय नमः, ओम कैलाशवासिने नमः, ओम जटाधराय नमः, ओम मृगपाणये नमः, ओम परशुहस्ताय नमः, ओम भीमाय नमः, ओम कृपानिधये नमः, ओम कालकाय नमः, ओम ललाटक्षाय नमः, ओम गंगाधराय नमः, ओम अंधकारशूरसूदन नमः, ओम कामरये नमः, ओम कपालिने नमः, ओम श्रीकंठाय नमः, ओम शूलपाणये नमः, ओम सिपिविष्टाय नमः, ओम वृषभारूढ़ाय नमः, ओम वृषांकाय नमः, ओम तिरुपांतकाय नमः, ओम कैलाशवासिने नमः, ओम जटाधराय नमः, ओम मृगपाणये नमः, ओम परशुहस्ताय नमः, ओम भीमाय नमः, ओम कृपानिधये नमः, ओम कालकाय नमः, ओम ललाटक्षाय नमः, ओम गंगाधराय नमः, ओम अंधकारशूरसूदन नमः, ओम कामरये नमः, ओम कपालिने नमः, ओम श्रीकंठाय नमः, ओम शूलपाणये नमः, ओम सिपिविष्टाय नमः, ओम वृषभारूढ़ाय नमः, ओम वृषांकाय नमः, ओम तिरुपांतकाय नमः, ओम कैलाशवासिने नमः, ओम जटाधराय नमः, ओम मृगपाणये नमः, ओम परशुहस्ताय नमः, ओम भीमाय नमः, ओम कृपानिधये नमः, ओम कालकाय नमः, ओम ललाटक्षाय नमः, ओम गंगाधराय नमः, ओम अंधकारशूरसूदन नमः, ओम कामरये नमः, ओम कपालिने नमः, ओम श्रीकंठाय नमः, ओम शूलपाणये नमः, ओम सिपिविष्टाय नमः, ओम वृषभारूढ़ाय नमः, ओम वृषांकाय नमः, ओम तिरुपांतकाय नमः, ओम कैलाशवासिने नमः, ओम जटाधराय नमः, ओम मृगपाणये नमः, ओम परशुहस्ताय नमः, ओम भीमाय नमः, ओम कृपानिधये नमः, ओम कालकाय नमः, ओम ललाटक्षाय नमः, ओम गंगाधराय नमः, ओम अंधकारशूरसूदन नमः, ओम कामरये नमः, ओम कपालिने नमः, ओम श्रीकंठाय नमः, ओम शूलपाणये नमः, ओम सिपिविष्टाय नमः, ओम वृषभारूढ़ाय नमः, ओम वृषांकाय नमः, ओम तिरुपांतकाय नमः, ओम कैलाशवासिने नमः, ओम जटाधराय नमः, ओम मृगपाणये नमः, ओम परशुहस्ताय नमः, ओम भीमाय नमः, ओम कृपानिधये नमः, ओम कालकाय नमः, ओम ललाटक्षाय नमः, ओम गंगाधराय नमः, ॐ अन्धकारशूरसूदन नमः। ॐ कामरये नमः। ॐ कपालिने नमः।